ओम श्री नारायण हृदय स्तोत्रम्। ओम अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गव ऋषिः अनुष्टुप छन्दः श्री लक्ष्मी नारायणो देवता श्री लक्ष्मी नारायण प्रीत्यर्थ जपे विनियोगः। अथ करन्यासः। ओम नारायणः परम ज्योतिरत्यंगुष्ठाभ्यां नमः। ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः। ओम नारायणः परो देव इति मध्यमाभ्यां नमः। ओम नारायणः परम धामेति अनामिकाभ्यां नमः। ओम नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः। ओम विश्वं नारायणः इति करतलपृष्ठाभ्यां नमः। ध्यानम्। ओम उदद्दादित्यसंगाक्षं पीतवाससमुच्यतं शंखं चक्रं गदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते। नारायणादविर्जातो जातो नारायणात् शिवः जातो नारायणान्दिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः राक्षन्नारायण नमोऽस्तुते। नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वन्नारायणः शुद्धो नारायण नमोऽस्तुते। नारायणस्त्वमेवासि नारायण हृदि संस्थः प्रेरकः प्रेरमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां दत्त्वा जपमिञ्जन्भावकं नानोपासमामार्गाणां भावकृतभावबोधकः भावकृतभावभूतस्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं तवेव परिकल्पितं त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्राता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तच्चिद्दिदो भवेत् सद्य सर्वथा सर्वदा विभो। पापिनामहैमकाङ्ग्यो दयालूनां त्वमग्रणी दयनीयो मदस्तोति तव कोत्र जगत्त्रये। त्वायाप्यहं न सृष्टेश्चैनश्चात्तव दयालुता आमयो वा न सृष्टेश्चौदशोऽब्धोतयः पापसङ्गपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽप्र पापेभ्यस्त्राता मे जगदीतले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या गुरुतस्त्वमेव सर्वं मम देवदेव। प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेतकविना सत्कृता तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वतः। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः सङ्कलितकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृदय जपेत् पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत्। एवं मध्ये द्विवारेण जपेल्लक्ष्मीहृदं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् सङ्कलितं शुभं स सर्वकाममाप्नोति आदिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः। यत्रैतत् पुस्तकं तिष्ठेल्लक्ष्मीन्नारायणात्मकं भूतप्रेतपिशाचांश्च वेत्ताल्लान् नश्येत् सदा लक्ष्मीहृदय प्रोक्तेन विधिना साधयेत् सुधीः।
भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधना लोके धन्यो भवति तत्त्ववित् नारायण हृदं नित्यं नारायण नमोऽस्तु ते इत्यथर्वणसहस्रोत्तरभागे नारायण हृदय स्तोत्रं सम्पूर्णमिति। ओम श्री नारायण हृदय स्तोत्रम। ओम अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गव ऋषिः अनुष्टुप छन्दः श्री लक्ष्मी नारायणो देवता श्री लक्ष्मी नारायण प्रीत्यर्थ जपे विनियोगः। अथ करन्यासः ओम नारायणः परम ज्योतिरत्यंगुष्ठाभ्यां नमः। ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः। ओम नारायणः परो देव इति मध्यमाभ्यां नमः। ओम नारायणः परम धामेति अनामिकाभ्यां नमः। ओम नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः। ओम विश्वं नारायणः इति करतलपृष्ठाभ्यां नमः। ध्यानम्। ओम उदद्दादित्यसंगाक्षं पीतवाससमुच्यतं शंखं चक्रं गदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तु ते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायणादविर्जातो जातो नारायणात् शिवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः राक्षन्नारायण नमोऽस्तु ते। नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मोक्षं सिद्धिर्नारायणः सुखं सर्वन्नारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणस्त्वमेवासि नारायण हृदि संस्थः प्रेरकः प्रेरमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां दत्त्वा जपमिञ्जन्भावकं नानोपासमामार्गाणां भावकृतभावबोधकः भावकृतभावभूतस्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वमेव परिकल्पितम् त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्रात्ता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तच्चिद्दिदो भवेत् सद्य सर्वथा सर्वदा विभो। पापिनामहैमकाङ्ग्यो दयालूनां त्वमग्रणी दयनीयो मदस्तोति तव कोत्र जगत्त्रये। त्वायाप्यहं न सृष्टेश्चैनश्चात्तव दयालुता आमयो वा न सृष्टेश्चौदशोऽब्धोतयः पापसङ्गपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽप्यपापेभ्यस्त्राता मे जगदीतले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या गुरुतस्त्वमेव सर्वं मम देवदेव। प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेतक विना सत्कृता तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वतः। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः संकलितकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेत् नारायणं पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृद जपेत् पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत्। एवं मध्ये द्विवारेण जपेत् लक्ष्मीहृदं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् संकलितं शुभं
स सर्वकाममाप्नोति आदिव्याधि भयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रैतत् पुस्तकं तिष्ठेल्लक्ष्मीन्नारायणात्मकं भूतप्रेतपिशाचांश्च वेत्ताल्लान्नश्येत् सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः भृगुवारेः च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधना लोके धन्यो भवति तत्त्ववित् नारायण हृदं नित्यं नारायण नमोऽस्तुते इत्यथर्वणसहस्योत्तरभागे नारायण हृदय स्तोत्रं सम्पूर्णमिति। ओम श्री नारायण हृदय स्तोत्रम्। ओम अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गव ऋषिः अनुष्टुप छन्दः श्री लक्ष्मी नारायणो देवता श्री लक्ष्मी नारायण प्रीत्यर्थ जपे विनियोगः। अथ करन्यासः ओम नारायणः परम ज्योतिरत्यङ्गुष्ठाभ्यां नमः। ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः। ओम नारायणः परो देव इति मध्यमाभ्यां नमः। ओम नारायणः परम धामेति अनामिकाभ्यां नमः। ओम नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः। ओम विश्वं नारायणः इति करतलपृष्ठाभ्यां नमः। ध्यानम् ओम उदद्दादित्यसंगाक्षं पीतवाससमुच्यतं शंखं चक्रं गदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते। नारायणादविर्जातो जातो नारायणात् शिवः जातो नारायणान्दिन्द्रो नारायण नमोऽस्तुते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः वहिर्नारायणः राक्षन्नारायण नमोऽस्तुते। नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वन्नारायणः शुद्धो नारायण नमोऽस्तुते। नारायणस्त्वमेवासि नारायण हृदि संस्थः प्रेरकः प्रेरमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां दत्त्वा जपमिञ्जन्भावकं नानोपासमामार्गाणां भावकृतभावबोधकः भावकृतभावभूतस्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं तवेव परिकल्पितं त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्रात्ता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तच्चिद्दिदो भवेत् सद्य सर्वथा सर्वदा विभो। पापिनामहैमकाङ्ग्यो दयालूनां त्वमग्रणी दयनीयो मदस्तोति तव कोत्र जगत्त्रये। त्वयाप्यहं न सृष्टेश्चैनश्चात्तव दयालुता आमयो वा न सृष्टेश्चौदशोऽब्धोऽथयः पापसङ्गपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यस्त्राता मे जगदीतले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या गुरुतस्त्वमेव सर्वं मम देवदेव। प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेतक विना सत्कृता तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वतः। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः संकलितकृत्य सर्वाभीष्टं वाप्नुयात्।
नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृद जपेत् पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत् एवं मध्ये द्विवारेण जपेल्लक्ष्मीहृदं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् संकलितं शुभं स सर्वकाममाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्र तत्पुस्तकं तिष्ठेल्लक्ष्मीन्नारायणात्मकं भूतप्रेतपिशाचांश्च वेत्ताल्लान्नश्येत् सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधना लोके धन्यो भवति तत्त्ववित् नारायणहृदं नित्यं नारायण नमोऽस्तुते इत्यथर्वणसहस्रोत्तरभागे नारायणहृदयस्तोत्रं सम्पूर्णमिति। ओम श्री नारायण हृदय स्तोत्रम्। ओम अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गव ऋषिः अनुष्टुप छन्दः श्री लक्ष्मी नारायणो देवता श्री लक्ष्मी नारायण प्रीत्यर्थ जपे विनियोगः अथ करन्यासः ओम नारायणः परम ज्योतिरत्यंगुष्ठाभ्यां नमः ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः ओम नारायणः परो देव इति मध्यमाभ्यां नमः ओम नारायणः परम धामेति अनामिकाभ्यां नमः ओम नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः ओम विश्वं नारायणः इति करतलपृष्ठाभ्यां नमः। ध्यानम् ओम उदद्दादित्यसंगाक्षं पीतवाससमुच्यतं शंखं चक्रं गदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तुते नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते नारायणादविर्जातो जातो नारायणात् शिवः जातो नारायणान्दिन्द्रो नारायण नमोऽस्तुते रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः राक्षन्नारायण नमोऽस्तुते नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वन्नारायणः शुद्धो नारायण नमोऽस्तुते नारायणस्त्वमेवासि नारायण हृदि संस्थः प्रेरकः प्रेरमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां दत्त्वा जपमिञ्जन् पावकं नानोपासमामार्गाणां भावकृतभावबोधकः भावकृतभावभूतस्वं मम सौख्यप्रदो भव त्वन्मायामोहितं विश्वं तवेव परिकल्पितं त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय न मे त्वदन्यः सन्त्रात्ता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तच्चिद्दिदो भवेत् सद्य सर्वथा सर्वदा विभो पापिनामहैमकाङ्ग्यो दयालूनां त्वमग्रणी दयनीयो मदस्तोति तव कोत्र जगत्त्रये त्वायाप्यहं न सृष्टेश्चैनश्चात्तव दयालुता आमयो वा न सृष्टेश्चौदशोऽब्धोतयः पापसङ्गपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽप्यपापेभ्यस्त्राता मे जगदीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या गुरुतस्त्वमेव सर्वं मम देवदेव
प्रार्थनादशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेतक विना सत्कृता तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वतः। एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद् यः संकलितकृत्य सर्वाभीष्टं वाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेत् नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृद जपेत् पुनर्नारायणं हृदं संपुष्टिकरणं जपेत्। एवं मध्ये द्विवारेण जपेत् लक्ष्मीहृदं हितत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् संकलितं शुभं स सर्वकाममाप्नोति आदिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रैतत् पुस्तकं तिष्ठेल्लक्ष्मीन्नारायणात्मकं भूतप्रेतपिशाचांश्च वेत्ताल्लान् नश्येत् सदा लक्ष्मीहृदय प्रोक्तेन विधिना साधयेत् सुधीः। भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधना लोके धन्यो भवति तत्त्ववित् नारायणहृदं नित्यं नारायण नमोस्तुते। इत्यथर्वणसहस्रोत्तरभागे नारायणहृदयस्तोत्रं सम्पूर्णमिति। ओम श्री नारायण हृदय स्तोत्रम। ओम अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गव ऋषिः अनुष्टुप छन्दः श्री लक्ष्मी नारायणो देवता श्री लक्ष्मी नारायण प्रीत्यर्थ जपे विनियोगः। अथ करन्यासः ओम नारायणः परम ज्योतिरत्यंगुष्ठाभ्यां नमः। ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः। ओम नारायणः परो देव इति मध्यमाभ्यां नमः। ओम नारायणः परम धामेति अनामिकाभ्यां नमः। ओम नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः। ओम विश्वं नारायणः इति करतलपृष्ठाभ्यां नमः। ध्यानम् ओम उदद्दादित्यसंगाक्षं पीतवाससमुच्यतं शंखं चक्रं गदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षान् नारायण नमोस्तुते। नारायणादविर्जातो जातो नारायणात् शिवः जातो नारायणादिन्द्रो नारायण नमोस्तुते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः राक्षन्नारायण नमोस्तुते। नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोस्तुते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वन्नारायणः शुद्धो नारायण नमोस्तुते। नारायणस्त्वमेवासि नारायण हृदि संस्थः प्रेरकः प्रेरमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां दत्त्वा जपमिञ्जन्भावकं नानोपासमामार्गाणां भावकृतभावबोधकः भावकृतभावभूतस्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं तवेव परिकल्पितं त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्रात्ता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं। यावत् सांसारिको भावो नमस्ते भावनात्मने तच्चिद्दिदो भवेत् सद्य सर्वथा सर्वदा विभो। पापिनामहैमकाङ्ग्यो दयालूनां त्वमग्रणी दयनीयो मदस्तोति तव कोत्र जगत्त्रये।
त्वायाप्यहं न सृष्टेश्चेन्नश्चात्तव दयालुता आमयो वा न सृष्टेश्चोदशोऽब्धोतयः पापसङ्गपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽप्यपापेभ्यस्त्राता मे जगदीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या गुरुतस्त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेतक विना सत्कृता तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वतः एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः सङ्कलितकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृद जपेत् पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत् एवं मध्ये द्विवारेण जपेत् लक्ष्मीहृदं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् सङ्कलितं शुभं स सर्वकाममाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्र तत्पुस्तकं तिष्ठेल्लक्ष्मीन्नारायणात्मकं भूतप्रेतपिशाचांश्च वेत्ताल्लान्नश्येत् सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः भृगुवारेः च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधना लोके धन्यो भवति तत्त्ववित् नारायणहृदं नित्यं नारायण नमोऽस्तुते इत्यथर्वणसहस्योत्तरभागे नारायणहृदयस्तोत्रं सम्पूर्णमिति। ओम श्री नारायण हृदय स्तोत्रम्। ओम अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गव ऋषिः अनुष्टुप छन्दः श्री लक्ष्मी नारायणो देवता श्री लक्ष्मी नारायण प्रीत्यर्थ जपे विनियोगः अथ करन्यासः ओम नारायणः परम ज्योतिरत्यङ्गुष्ठाभ्यां नमः ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः ओम नारायणः परो देव इति मध्यमाभ्यां नमः ओम नारायणः परम धामेति अनामिकाभ्यां नमः ओम नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः ओम विश्वं नारायणः इति करतलपृष्ठाभ्यां नमः। ध्यानम् ओम उदद्दादित्यसंगाक्षं पीतवाससमुच्यतं शंखं चक्रं गदापाणिं ध्याये लक्ष्मीपतिं हरिम् ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तुते नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते नारायणादविर्जातो जातो नारायणात् शिवः जातो नारायणान्दिन्द्रो नारायण नमोऽस्तुते रविर्नारायणं तेजश्चन्द्रो नारायणं महः वहिर्नारायणः राक्षन्नारायण नमोऽस्तुते नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वन्नारायणः शुद्धो नारायण नमोऽस्तुते नारायणस्त्वमेवासि नारायण हृदि संस्थः प्रेरकः प्रेरमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां दत्त्वा जपमिञ्जन्भावकं नानोपासमामार्गाणां भावकृतभावबोधकः भावकृतभावभूतस्वं मम सौख्यप्रदो भव त्वन्मायामोहितं विश्वं तवेव परिकल्पितं त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी
त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय न मे त्वदन्यः सन्त्रात्ता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तच्चिद्दिदो भवेत् सद्य सर्वथा सर्वदा विभो पापिनामहैमकाङ्ग्यो दयालूनां त्वमग्रणी दयनीयो मदस्तोति तव कोत्र जगत्त्रये त्वायाप्यहं न सृष्टेश्चैनश्चात्तव दयालुता आमयो वा न सृष्टेश्चौदशोऽब्धोतयः पापसङ्गपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽत्र पापेभ्यस्त्रात्ता मे जगदीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या गुरुतस्त्वमेव सर्वं मम देवदेव प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेतक विना सत्कृता तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वतः एतत् संकलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः संकलितकृत्य सर्वाभीष्टं वाप्नुयात् नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृद जपेत् पुनर्नारायणं हृदं सम्पुष्टीकरणं जपेत् एवं मध्ये द्विवारेण जपेल्लक्ष्मीहृदं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् संकलितं शुभं स सर्वकाममाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रैतत् पुस्तकं तिष्ठेल्लक्ष्मीन्नारायणात्मकं भूतप्रेतपिशाचांश्च वेत्ताल्लान्नश्येत् सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधना लोके धन्यो भवति तत्त्ववित् नारायणहृदं नित्यं नारायण नमोऽस्तुते इत्यथर्वणसहस्रोत्तरभागे नारायणहृदयस्तोत्रं सम्पूर्णमिति। ओम श्री नारायण हृदय स्तोत्रम्। ओम अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गव ऋषिः अनुष्टुप छन्दः श्री लक्ष्मी नारायणो देवता श्री लक्ष्मी नारायण प्रीत्यर्थ जपे विनियोगः अथ करन्यासः ओम नारायणः परम ज्योतिरत्यंगुष्ठाभ्यां नमः ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः ओम नारायणः परो देव इति मध्यमाभ्यां नमः ओम नारायणः परम धामेति अनामिकाभ्यां नमः ओम नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः ओम विश्वं नारायणः इति करतलपृष्ठाभ्यां नमः। ध्यानम् ओम उदद्दादित्यसंगाक्षं पीतवाससमुच्यतं शंखं चक्रं गदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तुते नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षात् नारायण नमोऽस्तुते नारायणादविर्धातो जातो नारायणात् शिवः जातो नारायणान्दिन्द्रो नारायण नमोऽस्तुते रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः राक्षन्नारायण नमोऽस्तुते नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तुते नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं
सर्वन्नारायणः शुद्धो नारायण नमोऽस्तुते। नारायणस्त्वमेवासि नारायण हृदि संस्थः प्रेरकः प्रेरमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां दत्त्वा जपमिञ्जन् पावकं नानोपासमामार्गाणां भावकृतभावबोधकः भावकृतभावभूतस्वं मम सौख्यप्रदो भव त्वन्मायामोहितं विश्वं त्वमेव परिकल्पितं त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय न मे त्वदन्यः सन्त्रात्ता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तच्चिद्दिदो भवेत् सद्य सर्वथा सर्वदा विभो पापिनामहैमकाङ्ग्यो दयालूनां त्वमग्रणी दयनीयो मदस्तोति तव कोत्र जगत्त्रये त्वायाप्यहं न सृष्टेश्चैनश्चात्तव दयालुता आमयो वा न सृष्टेश्चौदशोऽब्धोतयः पापसङ्गपरिक्रान्तः पापात्मा पापरूपद्रक् त्वदन्यः कोऽप्यपापेभ्यस्त्राता मे जगदीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या गुरुतस्त्वमेव सर्वं मम देवदेव प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेतकविना सत्कृता तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वतः एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः सङ्कलितकृत्य सर्वाभीष्टं वाप्नुयात् नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृद जपेत् पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत् एवं मध्ये द्विवारेण जपेल्लक्ष्मीहृदं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् सङ्कलितं शुभं स सर्वकाममाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रैतत् पुस्तकं तिष्ठेल्लक्ष्मीन्नारायणात्मकं भूतप्रेतपिशाचांश्च वेत्ताल्लान्नश्येत् सदा लक्ष्मीहृदय प्रोक्तेन विधिना साधयेत् सुधीः भृगुवारे च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधना लोके धन्यो भवति तत्त्ववित् नारायणहृदं नित्यं नारायण नमोऽस्तुते इत्यथर्वणसहस्रोत्तरभागे नारायणहृदयस्तोत्रं सम्पूर्णमिति। ओम श्री नारायण हृदय स्तोत्रम। ओम अस्य श्री नारायण हृदय स्तोत्र मंत्रस्य भार्गव ऋषिः अनुष्टुप छन्दः श्री लक्ष्मी नारायणो देवता श्री लक्ष्मी नारायण प्रीत्यर्थ जपे विनियोगः अथ करन्यासः ओम नारायणः परम ज्योतिरत्यङ्गुष्ठाभ्यां नमः ओम नारायणः परम ब्रह्मेति तर्जनीभ्यां नमः ओम नारायणः परो देव इति मध्यमाभ्यां नमः ओम नारायणः परम धामेति अनामिकाभ्यां नमः ओम नारायणः परो धर्म इति कनिष्ठिकाभ्यां नमः ओम विश्वं नारायणः इति करतलपृष्ठाभ्यां नमः। ध्यानम् ओम उदद्दादित्यसंगाक्षं पीतवाससमुच्यतं शंखं चक्रं गदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ओम नमो भगवते नारायणाय। श्रीमन्नारायणो ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तुते। नारायणः परो देवो दाता नारायणः परः नारायणः परो ध्याता नारायणः नमोऽस्तुते। नारायणः परं धाम ध्याता नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तुते। नारायण परो बोधो विद्या नारायणः परा विश्वं नारायणः साक्षान् नारायण नमोऽस्तुते।
नारायणादविर्धातो न जातो नारायणाच्छिवः जातो नारायणान्दिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणं तेजश्चन्द्रो नारायणं महः बहिर्नारायणः राक्षन्नारायण नमोऽस्तु ते। नारायण उपास्यः स्याद्गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं सर्वन्नारायणः शुद्धो नारायण नमोऽस्तु ते। नारायणस्त्वमेवासि नारायण हृदि संस्थः प्रेरकः प्रेरमाणानां त्वया प्रेरितमानसः त्वदाज्ञां शिरसां दत्त्वा जपमिञ्जन्भावकं नानोपासमामार्गाणां भावकृतभावबोधकः भावकृतभावभूतस्वं मम सौख्यप्रदो भव। त्वन्मायामोहितं विश्वं त्वमेव परिकल्पितं त्वदधिष्ठानमात्रेण सैव सर्वार्थकारिणी त्वमेवैतां पुरस्कृत्य मम कामाद् समर्पय। न मे त्वदन्यः सन्त्रात्ता त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यरूपकं यावत् सांसारिको भावो नमस्ते भावनात्मने तच्चिद्दिदो भवेत् सद्य सर्वथा सर्वदा विभो। पापिनामहैमकाङ्ग्यो दयालूनां त्वमग्रणी दयनीयो मदस्तोति तव कोत्र जगत्त्रये। त्वायाप्यहं न सृष्टेश्चैनश्चात्तव दयालुता आमयो वा न सृष्टेश्चौदशोऽब्धोतयः पापसङ्गपरिक्रान्तः पापात्मा पापरूपधृक् त्वदन्यः कोऽप्र पापेभ्यस्त्राता मे जगदीतले। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या गुरुतस्त्वमेव सर्वं मम देवदेव। प्रार्थना दशकं चैव मूलाष्टकमथापि वा यः पठेत् शृणुया नित्यं तस्य लक्ष्मी स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेतकविना सत्कृता तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी क्रुध्यति सर्वतः। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं तथा नारायणात्मकं जपेद्यः सङ्कलितकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयमादौ जपत्वा ततः पुरं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जपत्वा पुनर्लक्ष्मीहृद जपेत् पुनर्नारायणं हृदं सम्पुष्टिकरणं जपेत्। एवं मध्ये द्विवारेण जपेल्लक्ष्मीहृदं हि तत् लक्ष्मीहृदयं स्तोत्रं सर्वमेतत् प्रकाशितं तद्वज्जपादिकं कुर्यादेतत् सङ्कलितं शुभं स सर्वकाममाप्नोति आदिव्याधि भयं हरेत्। गोप्यमेतत् सदा कुर्यान् सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं मुक्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रैतत् पुस्तकं तिष्ठेल्लक्ष्मीन्नारायणात्मकं भूतप्रेतपिशाचांश्च वेत्ताल्लान् नश्येत् सदा लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधीः। भृगुवारेः च रात्रौ तु पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः। गोपनात् साधना लोके धन्यो भवति तत्त्ववित् नारायणहृदं नित्यं नारायण नमोऽस्तु ते। इत्यथर्वणसहस्योत्तरभागे नारायणहृदयस्तोत्रं सम्पूर्णमिति।